नरसिंहाय नमः। ओम श्री लक्ष्मी नरसिंहाय नमः। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अखिल भुवन अखिल भुवन जन्म स्थेम भंगादि लीले विनत विविध भूत व्रात रक्षैक दीक्षे श्रुति शिरसि विदीप्ते ब्रह्मनि श्रीनिवासे भवतु मम परस्मिन् शमुषि भक्ति रूपा श्रीमाधवाद्रि जलजद्वय नित्य सेवा प्रेमा विलासय परांकुश पाद भक्तं कामादि दोष हरमात्म पदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूढ़ां रामानुजं यतिपतिं प्रणमामि मूढ़ां। श्रीशैले सदया पात्रं दीभक्त्यादि गुणान्नवम् यतीन्द्र प्रवणं वंदे रम्य जामातरं मुनिं लक्ष्मीनाथ समारंभां नाथ यामुन मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां यो नित्यमच्युत पदां भुज युग्म रुक्मं व्यामोहतस्त दितराणि त्रिणाय मेने अस्मद् गुरोर् भगवतो अस्य दयैक सिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। माता पिता युवतयस्तनया विभूति सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तधङ्ग्रयुगलं प्रणमामि मूढ़ां भूतं सरस्य महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखर योगिवाहान् भक्ताङ्घ्रिरेणु परकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। ओम भगवन्नारायणाभिमतानुरूप स्वरूप रूप गुण विभव ऐश्वर्यशीलाद्यनवधिकातिशय असंख्येय कल्याण गुणगणां पद्मवनालयां भगवतीं श्रियं देवीं नित्यानपायिनीं निरवध्यां देवदेव दिव्यमहिषीं अखिल जगन्मातरम् अस्मन्मातरम् अशरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्ये। ध्यानम् वंदे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां नम वंदे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां
हस्ताभ्याम अभय प्रदाम मणिगण नाना विधय भूषिताम भक्ताभीष्ट फल प्रदाम हरिहर ब्रह्मादि सेविताम पार्श्वे पंकज शंख पद्म निधिभिर्युक्ताम सदा शक्ति सरस जनयने सरोज हस्ते धवलतरांचो गंधमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरि प्रसीद मह्यम प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मांशुचिं स्वाहां स्वधां सुधां ध्यानां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसंभवां अनुग्रहपरां वृद्धिं अनघां हरिवल्लभां अशोकां तां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिराम् इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं शयनसौम्यां शुभप्रदाम् नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातन्नमामि कमले कमलायताक्षी श्रीविष्णुकमलवासिनि विश्वमातः क्षीरोजदे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततम् नमतां शरण्ये हरिः ओम् शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य दुरदवक्त्राध्या पारिषध्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनर्तारं शक्तेर्पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अभिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ओम नमो विष्णवे प्रभ विष्णवे श्री वैशंपायन उवाच श्रुत्वा धर्मान शेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरो उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमत्यन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्म संसार बन्धनात् श्री भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चाद्यन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च अनाधिरतनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं एष मे सर्वधर्मानां धर्मो अधिगतमो मतः
यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चे नरस्सदां परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यत्परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो अव्ययपिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोन्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोन्नाम सहस्रस्य वेदव्यासो महान् ऋषिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं ब्रह्मविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोः दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरितिबीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खपन्नन्दकीचक्रीति कीलकम् शाङ्खधन्वागदाधर इत्यस्त्रम् रथाङ्गपान्यक्षोभ्येति नेत्रम् त्रिसामासामगस्सामीति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु कैकर्यरूपे श्री गोविन्द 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 श्रीमहाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे क्रौञ्चद्वीपे रमणकवर्षे ऐन्द्रखण्डे अमेरिकादेशे इलियोनाइस् प्रदेशे चिकागोनगरतः अस्मद्गृहे भगवद्भागवत आचार्यसन्निधौ अस्मिन् वर्तमानव्यावहारिकप्रभवादिषष्ठिसंवत्सराणां मध्ये श्रीसर्वरीनामसंवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे अष्टम्यां तिथौ शुभनक्षत्रे स्वातीनक्षत्रे श्रीनारसिंह पेरुमाळ् मासतिर्नक्षत्रमहोत्सवे नरसिंह परब्रह्मणे नमः श्रीनरसिंह अनुग्रह सुदर्शन नारसिंह अनुग्रहसिद्ध्यर्थम् श्रीनरसिंह मासतिर्नक्षत्रमहोत्सवे सुदर्शन तिरुनक्षत्रमहोत्सव अनुरूप श्री स्वातिनक्षत्रयुक्ते शुभवासरे भौमवासरे शुभसन्ध्यायां सायं सन्ध्यायां श्री श्रीनिवास रामानुज अन्तर्जातीय प्रवचनगोष्ठी सदस्येभ्यः सकुटुम्बस्य क्षेमस्थैर्य धैर्य वीर्य विजय अभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् अचन्द्रार्गं वंशाभिवृद्ध्यर्थं मनो अभिलषितकामनासिद्ध्यर्थं सत्सन्तानप्राप्त्यर्थं सत्सन्तानाभिवृद्ध्यर्थं कल्याणपरम्परासिद्ध्यर्थं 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 मम राजद्वारे राजगृहे कार्यालये वैद्यालये विद्यालये वृत्तिव्यापारे सर्वतोमुख अभिवृद्धिसिद्ध्यर्थं सर्वतोमुख अभिवृद्धिसिद्ध्यर्थं भगवद्भागवताचार्य कैङ्कर्यपरतासिद्ध्यर्थं सायङ्काले श्री हनुमान् चालीसा युक्त श्री विष्णुसहस्रनाम पारायणम् आचार्यमुखेन कारयिष्ये ध्यानम् क्षीरोदन्वप्रदेशे शुचिमनि विलसत् सैकते मोक्तिकानाम् माला क्लुप्ता सनस्त स्फटिकमणिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचिते मुक्तपीयूषवर्षैः
आनन्दीनः पुनीयात् हरिनयनगदाशङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसुरनीलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोद्योमुखविदहनौ यस्य वास्तेयमद्भिः अन्तस्थं यस्य विश्वं सुरनरकगोभोगिगन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिहृद्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघस्यामं पीतकौसेयवासं श्रीवत्सांकं कौस्तुभोद्भासितांगं पुण्योपेतं पुंडरीकायताक्षं विष्णुं वंदे सर्वलोकैकनाथं सशंखचक्रं सकिरीटकुंडलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहपुश्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूताधिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्पष्टास्तविष्टस्तविरोध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघ पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिः शुचिस्रवाः अमृतस्यास्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्टश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरूर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यमेश्वासौ मही भर्ता श्रीनिवासः सतां गतिः अनिरुद्धस्सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभप्रजापतिः अमृत्यः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः
अजो दुर्मश्च नक्षरास्त विसुतात्मा सुरारिह गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषस्त्रग्वी वाचस्पतिरुदारधी अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा समृतः संप्रमर्दनः सुप्रसाद प्रसन्नात्मा विश्वदृक्विश्वभुक्विभुः सत्कर्ता सत्कृतस्साधुर्जह्नन्नारायणो नरः असङ्ख्येयो अप्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थ सिद्ध सिद्ध संकल्प सिद्धि सिद्धि साधना वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धन वर्धमानश्च विविक्त स्तुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिविविश्व प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्योऽव्यक्तरूपश्च सहस्रजितरन्तचित् इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रदित प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः अनुकूलशतावत्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भशरीरभृत् महार्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षज्ञो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृतुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरथोक्षजः पृतुः सुदर्शन काल परमेष्ठि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणं बीजम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञेज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शेन वृत्तात्मा सर्वज्ञो ज्ञानोत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद् मनोहरो चित्तक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदक्षरमसक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः
शरीरभूतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपस्सोमः पुरुजित् पुरुषोत्तमः विनयो जयस्तत्यसन्धो दक्षारस्सात्वताम्पति जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदतिशयो अन्तकः अजो महार्हस्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रयसाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो अजित कृष्णो दृढ संकर्षणो अच्युतः वर्णो वारुणो गुप्ता पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरशुर्दारुणो द्रविणप्रद दिवस्पिक् सर्वदिग्व्यासो वाचस्पतिरयो निजः सामा सामगः सामा निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमश्रान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोप्ता विषभाक्षो विषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः उदीर्ण सर्वदश्चक्षुरनीशस्यास्वदस्थिरः भूषयो भूषणं भूते विशोकशोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धोऽप्रतिरतः प्रद्युम्नोऽमित विक्रमः कालनेमिनिः शौरी शूरशूरजनेश्वरः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्तनः महाक्रमो महाकर्मा महातेजा महोरगः स्तव्यस्तव प्रियस्तोत्रं श्रुतिस्तोतारणप्रियः पुण्यकीर्त्यनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्त्यव्यक्तः सप्तमूर्तिशतानः एको नैकः स वक्कः किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो मातवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्योक्ताशीयचलश्चलः मानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेधजो धन्या सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्भेद विदेकपः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः
महारदो महागतो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्य पावनोऽनिलः अमृतसुव्रतसिद्धशत्रुजिच्छत्रुतापनः सहस्रार्चिस्सप्तजिह्वा सप्तैधा सप्तवाहनः अनर्बृहत्कृशस्थूलो गुणभिर्निर्गुणो महान् भारभृत्कथितो योगी योगी स सर्वकामदः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः सत्त्ववान् सात्विकः सत्य सत्यधर्म परायणः विहाय सगतिर्ज्योति सुरुचिरुहुत भुग्विभुः अनन्तहृतबुद्भोक्ता सुखदो नैकदोऽग्रजः सनात् सनातनतमः कपिलः कपिरव्ययः अरौद्र कुण्डली चक्री विक्रम योर्जित शासनः अक्रूरपेशलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणस्तत्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीरजितमन्युर्भयापः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः आधारनिलयो धातः पुष्पहास प्रजागरः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः यज्ञभृद्यज्ञसाधनः आत्मयोनि स्वयं जातो वैखानः सामगायनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः सर्वप्रहरणायुध ॐ नम इति वनमाली गदी सैंगी सिंखी चक्री च नंदकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु वनमाली गदी सैंगी सिंखी चक्री च नंदकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु गोविन्दा हरि गोविन्दा इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् एदं शुनिया नित्यं यच्छापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमुद्धस्य क्षुद्धस्य भौमाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थात् तमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाः भक्तिमान्यस्य दोत्थाय शुचिस्सद्गतमानसः सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति अनुत्तमम्
अभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोदतिमान् बलरूपगुणान्वितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनां भयान्मुच्येत भीतस्तो मुच्येदापन्नापदः दुर्गा नित्रत्याशु पुरुष पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां अशुभं विद्यते क्वचित् जन्मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मसुरक्षान्ति श्रीधिति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जोषचन्द्रार्कनक्षत्र खन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विदितानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य चराचरम् इन्द्रियाणि मनो बुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचार प्रथमं परिकल्पितः आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषय पितरो देवा महाभूता निधातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तासाङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुमद्भूतं पृथग्भूतानेकशः त्रीण्लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितम् पठेति चेत् पुरुष श्रेय प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगत प्रभवव्ययम् भजन्ति ये पुष्कराक्षं नते यान्ति पराभवं नते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तमां भक्तानां अनुरक्तानां त्राता भव जनार्दनां श्री भगवान् उवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन सुत एव न संशयः सुत एव न संशयो नम इति व्यास उवाच वासनाद् वासुदेवस्य वासदं ते जगत्त्रयं सर्वभूतनिवासो श्री वासुदेव नमोऽस्तु ते श्री वासुदेव नमोऽस्तु ॐ नम इति पार्वती उवाच केनोपायेन लघुना विष्णोन्नाम सहस्रकं पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननोम नम इति ब्रह्मोवाच नमोस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्री सहस्रकोटियुगधारिणोम नम इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्री भगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विघ्नाः स्थितिलाश्च भीताः पुरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्ति आर्ता विषन्नाः स्थितिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्ति यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनावात् प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु इति श्रीमहाभारते शतसहस्रिकायां संहितायां वैयासिक्याम् अनुशासनिकपर्वणि मोक्षधर्मे श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णोः दिव्यसहस्रनामस्तोत्रनाम एकोनपञ्चाशदधिकशततमोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु ओम अस्मद्गुरुभ्यो नमः श्रीमते रामानुजाय नमः जय हो रामानुजा जय जय रामानुजा
ఇక ఈ నరసింహ అవతార ఆవిర్భావం అన్నట్టుగా ఈ సుదర్శన నరసింహుల యొక్క ప్రత్యేకత అన్నట్టుగా ఈరోజు స్వాతి నక్షత్రం, నిన్న చిత్త నక్షత్రం అయితే మరి ఇక్కడ మంగళవారం అయింది కదా, మరి అందుకని హనుమాన్ చాలీసా అని శ్రీనివాస ఆచార్యులు వారు అందిస్తారా. శ్రీ గురుచరణ సరోజరజ నిజమన ముకుర సుధారి వరణౌ రఘుబర బిమల జసు జోదాయక ఫలచారి బుద్ధిహీన తనుజానికై సుమిరౌ పవన కుమార్ బల బుద్ధి విద్యా దేహు మోహి హరహు కలేశ వికార్. జయ హనుమాన్ జ్ఞాన గుణసాగర, జయ కపీసతిహు లోక ఉజాగర, రామదూత అతులిత బలధామ, అంజని పుత్ర పవన సుతనామ, మహావీర విక్రమ బజరంగి, కుమతి నివార సుమతి కేసంగి, కంచన వరణ విరాజ సుభేశ, కానన కుండల కుంచిత కేశ, హాత భజ్రవ ధ్వజా విరా, జయ కాంధే మోజ జనే ఊసా, జయ శంకర సువన కేసరి నందన తేజ ప్రతాప మహాజగబందన, విద్యావాన గుణీయతి చాతుర రామ కాజు కరి భేకో ఆతుర, ప్రభు చరిత్ర సుని భేకో రసియా, రామలకన సీ తామన బసియా, సూక్ష్మ రూపధరి సియది కావా, బిగట రూపధరి లంక జరావా, భీమ రూపధరి అసుర సమారే, రామచంద్రకే కాజు సవారే, లాయ సజీవన లఖన జియాయ, శ్రీ రఘుబీర హరిశివరులాయ, రఘుపతి గీని భౌత బడాయి, తుమ్మమ ప్రియ భరతై సమభాయి, సహస బదన తుమరోజ సగావై, అసగై శ్రీపతి కంఠలగావై, సనకాదిక బ్రహ్మాది మునీసా, నారద శారద సహిత అహీసా, జమకుబేరది పాల జహాతే, కవి కోబిదకై సఖే కహాతే, తుమ ఉపకార సుగ్రీవై కీనా, రామ మిలాయ రాజపరదీన్హా, తుమరో మంత్ర విభీషణ మానా, లంకేశ్వరభై సభ జగజాన, జుగు సహస్ర జోజన పరభాను, లీల్యోత్సాహి మధుర ఫలజాను, ప్రభు ముద్రికా మేలి ముఖమాహి, జలదిలాంగికే అచ్రజనాహి, దుర్గమ కాజు జగతికే జయతే సుగమాను, ఆపన తేజ సమారో ఆపే, తీనో లోకు హాకతే కాపే, భూత విశాచ నికట నహీ ఆవే, మహావీర జబ నామ సునావై, నాశయ రోగు హరే సబ పీరా, జపత నిరంతర హనుమత బీరా, సంకటతే హనుమాన చుడావై, మన క్రమ వచన ధ్యాన జోలావై, సబుపుర రామ తపస్వీ రాజా, తినికే కాజు సకల తుమ సాజా, ఔరు మనోరథ జో కోయిలావై, సోయ అమిత జీవన పలపావై, చారో జుగు పరతాప తుమారా, హే పరిశుద్ధ జగత ఉచియారా, సాధు సంతకే తుమ రకవారే, అసుర నికందన రామ దులారే, అష్ట సిద్ధి నవనిధి కేదాత, అసుబర దీన జానకీ మాత, రామ రసాయన తుమరే పాస, సదారహో రఘుపతి కేదాస, తుమరే భజన రామ కోపావై, జనమ జనమకే దుఃఖ విసరావై, అంతకాల రఘుపతి పురజాయి, జా జన్మారి భక్త కహాయి, ఔర దేవత చిత్తిన ధరై, హనుమదసేయి సర్వసుఖకరై, సంకట కటేమిటై సబు పీరా, జోసుమిరే హనుమత బలబీరా, జై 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 హనుమాన్ గుసాయి, కృపా కరో గురు దేవకినాయి, జోసత బార పాఠకర కోయి, చూటై బంది మహాసుఖోయి, జోయహ పడే హనుమాన్ చాలీసా, హోయ సిద్ధి సాకి గౌరీసా, తులసీదాస సదా హరి చేరా, కీ జయనాథ హృదయ మహడేరా, పవన తనయ సంకట హరణ మంగళమూరతి రూప, రామ లఖన సీతా సహిత హృదయ బసౌ సుర భూప్. రామ లక్ష్మణ జానకి జై బోలో హనుమాన్ కీ, రామ లక్ష్మణ జానకి జై బోలో హనుమాన్ కీ, రామాయ రామ భద్రాయ రామచంద్రాయ వేదసే, రఘునాథాయ నాథాయ సీతాయ పతయే నమః. రాజా రామచంద్ర భగవాన్ కీ జై, పవన సుత హనుమాన్ కీ జై. ఓం త్వమస్మిన్ కార్య నిర్యోగే ప్రమాణం హరిసత్వమ, ఓం త్వమస్మిన్ కార్య నిర్యోగే ప్రమాణం హరిసత్వమ, హనుమన్ యత్నమాస్థాయ దుఃఖక్షయకరో భవ. ఓం త్వమస్మిన్ కార్య నిర్యోగే ప్రమాణం హరిసత్వమ, హనుమన్ యత్నమాస్థాయ దుఃఖక్షయకరో భవ. సీతా లక్ష్మణ భరత శత్రుఘ్న హనుమత్ సమేత
శ్రీ రామచంద్ర భగవాన్ కి జై, భవన శుద్ధ హనుమాన్ కి జై, జై జై హో జై హో శ్రీమతే రామానుజాయ నమః. ఇక మన అందరికీ కూడా ఏమిటో పర్వదినాలు పర్వదినాలు అన్నట్టుగానే ప్రారంభం తల్లి గోదాదేవి తిరునక్షత్రంతో ప్రారంభమైంది. ప్రతిరోజు ఒక పర్వదినమే మనకింకా. అటు పూర్వ పల్గొని, ఆ తర్వాత ఉత్తర పల్గొని అనగానే మహాలక్ష్మి, ఇక ఆ తర్వాత హస్త నక్షత్రం అనగానే బదిరిగా నరనారాయణుల తిరునక్షత్రం. హస్త నక్షత్రం అయిందనగానే చిత్త నక్షత్రం వచ్చేటప్పటికి సుదర్శన పెరుమాళ్ తిరునక్షత్రం. ఇక ఈరోజు స్వాతి నక్షత్రం నరసింహ అవతారం అయినటువంటి మనకి నరసింహ అవతార ఆవిర్భావం అన్నట్టు స్వాతి నక్షత్రం ఈరోజు. ఇటు చిరంజీవి స్వామివారి నక్షత్రము, అన్ని విధాల ఆచార్యుల యొక్క స్మరణ. రండి రండి, ఇవాళ పాట అందించడానికి మన రాధారాణి గారికి స్థానంలో మన జయశ్రీ గారు వచ్చి ఉన్నారు. జయ జయ సింహనారాయణ అమ్మ. జయశ్రీ గారు, జయ జయ సింహనారాయణ, అందించండి రద్మ. హనుమాచారి కీర్తన ఓ పవనాత్మజ. ఓకే. ओ पवनात्मज ओ घनुडा, ओ पवनात्मज ओ घनुडा, पापु बापनगा परगितिगा, ओ पवनात्मज ओ घनुडा, ओ घनुडा. ओ हनुमन्तुडा उदयाचल निर्वाहक निज सर्व प्रबला, ओ हनुमन्तुडा उदयाचल निर्वाहक निज सर्व ప్రబలా, తేహము మోచిన తెగువకు నిటువలే, తేహము మోచిన తెగువకు నిటువలే, సాహసమిటువలే చాటిపిగా, ఓ పవనాత్మజవో ఘనుడా, బాపు బాపనగా పరగితిగా, ఓ పవనాత్మజ ఓ ఘనుడా. ఓ దశముఖ హర ఓ వెంకటపతి పాద సరోరుహ పాలకుడా, ఓ దశముఖ హర ఓ వెంకటపతి పాద సరోరుహ పాలకుడా, ఈ దేహముతో ఇన్ని లోకములు మీ దేహమేక నిలచితిగా, ఈ దేహముతో ఇన్ని లోకములు నీ దేహమేక నిలచితిగా, ఓ పవనాత్మజ ఓ గనుడా, బాపు బాపనగా పరగితిగా, ఓ పవనాత్మజ ఓ గనుడా, జయ జయ సింహనారాయణ. శ్రీమతే రామానుజాయ నమః. జయ హో రామానుజ. జయ జయ రామానుజ.